मुण्डायै नमः, अम्बिकायै नमः, मुण्डकायै नमः, प्रवणारायै नमः, ध्रुवलोचन मर्दनायै नमः, सर्वदेवतास्तायै नमः, सर्वदेवस्तुतायै नमः, सौम्यायै नमः, सुरासुरनमस्कृतायै नमः, कालरात्रे नमः, कालदयै नमः, वाग्देव्यै नमः, वरारोहायै नमः, वरायै नमः, वारिदासनायै नमः, चित्रगन्धायै नमः, चित्रभार्याङ्गाय नमः, नीलाञ्जनायै नमः, सुरपूजितायै नमः, रक्तमाद्यै नमः, निरञ्जनायै नमः, चतुरास्त्रसाम्राज्यै नमः, चतुर्वर्गफलप्रदायै नमः, हंससनाय नमः, ब्रह्मविष्णुशिवात्मिकाय नमः, मातृकायै नमः, ॐ शक्तिरूपिणे नमः, ॐ दिव्यशक्तिप्रदायै नमः, योगसिद्धिप्रदायै नमः, चित्राम्बर्याय नमः, प्रणवर्धस्वरूपिणे नमः, जगज्जन्ये नमः। इति श्री सर्वा सरस्वती अष्टोत्तर शतना।